ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिर्हरिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्थे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमस्सर्वेभ्यः श्रोतृभ्यः बहुभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र साधारणस्वरप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे षष्ठः पाठः गतपाठः प्रवृत्तः। अत्र सर्वादौ अस्माभिः सूत्रं पठितम् एकश्रुतिदूरात् सम्बुद्धौ इति। दूरात् सम्बोधने वाक्यम् एकश्रुति स्यात् त्रैसुर्यापवादः। आगच्छ भो माणवक नाम त्रैसुर्यं न भवति, नाम तत्र उदात्तो वा अनुदात्तो वा स्वरितो वा न भवति, भिन्नः एव कश्चन अत्र सदृशः समानः एव स्वरः अथवा समानमेव श्रवणं प्रकृते भवति। अचाम् ततः अग्रिमं सूत्रमस्माभिः पठितं यज्ञकर्मण्यजपन्यूखसामसु। अत्र यज्ञक्रियायां मन्त्रः एकश्रुतिः स्यात् जपादीन् वर्जयित्वा इति अर्थः दृष्टः। अग्नेर्मूर्धादिवः ककुत् इति उदाहरणं दृष्टं। ततः यज्ञेति किं प्रत्युदाहरणं स्वाध्यायकाले त्रैस्वर्यमेव, नाम तदा तु त्रैस्वर्यमेव भवति इति। अजपेति किं ममाग्ने वर्चो विहवेष्वस्तु इति। अयं जपादिविषयः इति कृत्वा प्रकृते तत्र एकश्रुतिः न भवति। जपो नाम उपांशुप्रयोगः, यथा जले निमग्नस्य। न्यूङ्खा नाम षोडश ओकाराः गीतिषु सामाख्या इति जपशब्दस्य उपांशु न्यूङ्खाशब्दस्य अपि च तत्र सामशब्दस्य च अर्थाः क्रमशः प्रतिपादिताः ग्रन्थकारेण। ततः अग्रिमं सूत्रम् अस्माभिः पठितम् उच्चैस्तरां वा वषट्कारः इति। यज्ञकर्मणि वौषडशब्दः उच्चैस्तरां वा स्यात्, नाम उदात्ततरः स्वरः एषः कश्चन विशिष्टः भवति। वषट्कारः उच्चैस्तरां वा स्यात् एकश्रुतिर्वा, विकल्पेन तत्र एकश्रुतिरपि भवति इत्युक्तं। ततः तत्र उदाहरणं तु तदेव वौषट् अथवा वषट् इति। तदनन्तरं सूत्रं पठितं विभाषा छन्दसि। छन्दसि विभाषा एकश्रुतिः स्यात् इति अर्थः दृष्टः। ततः उक्तं व्यवस्थितविभाषेयं संहितायां त्रैस्वर्यं ब्राह्मणे एकश्रुतिर्बहुर्जानाम् अन्येषां यथा सम्प्रदायं व्यवस्था, नाम व्यवस्थितविभाषया प्रकृते एकश्रुतिः भवत्यपि एकश्रुतिः नापि भवति इति विशेषः। एवं खलु। ततः तत्र सूत्रान्तरम् अस्माभिः पठितं न सुब्रह्मण्यायां स्वरितस्य तु उदात्तः। सुब्रह्मण्याख्ये निगदे यज्ञकर्मणि इति विभाषा छन्दसि इति च प्राप्ता एकश्रुतिः न स्यात्, स्वरितस्य उदात्तश्च स्यात् इति अर्थः दृष्टः। उदाहरणं तावत् सुब्रह्मण्योम् इति पठितम्। ततः
सुब्रह्मणि साधुरिति यत् न च एकादेश उदात्तेनोदात्तः इति सिद्धे पुनरत्र इदम् उदात्तविधानं व्यर्थमिति वाच्यं तत्र अनुदात्त इत्यस्य अनुवृत्तेः इति तत्र एतत् सूत्रसम्बद्धाः सिद्धान्ताः विचारिताः। ततः वार्तिकं पठितम् असावित्यन्तः इति। तस्मिन्नेव निगदे प्रथमान्तस्य अन्तः उदात्तः स्यात् इति अर्थः दृष्टः। गार्ग्यो यजते इति तत्र उदाहरणं दृष्टं। ञत्वात् प्राप्तः आद्युदात्तः अनेन बाध्यते, नाम प्रकृतवार्तिकेन बाध्यते इति। ततः अमुष्येत्यन्तः इति वार्तिकान्तरं पठितं। षष्ठ्यन्तस्यापि प्रागवत् इत्युक्तम्। दाक्षेः पिता यजते। ततः स्यान्तस्योपोत्तमञ्च इति वार्तिकान्तरं पठितं। स्यान्तस्य उपोत्तमम् अन्तिमं च यद् वर्तते तस्य चाद् अन्तः तेन द्वौ उदात्तौ अत्र भवतः इति उक्तम्। गार्ग्यस्य पिता यजते। ततः पुनः वार्तिकं पठितं। वा नामधेयस्य स्यान्तस्य नामधेयस्य उपोत्तमम् उदात्तं वा स्यात् विकल्पेन उदात्तत्वं भजते इति। देवदत्तस्य पिता यजते एवं देवदत्तस्य पिता यजते इति उदाहरणत्वेन तत्र दृष्टं। ततः देवब्रह्मणोरनुदात्तः इति अग्रिमं सूत्रं पठितुम् अस्माभिः आरब्धम्। अस्य सूत्रस्य पदच्छेदः समासविग्रहः च अस्माभिः गतपाठे कृतः। समीचीनं। तत्र सूत्रार्थः तु अधुना द्रष्टव्यः वर्तते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। सुब्रह्मण्योमिति तत्र साधुः इति यत् तित्स्वरितं यतो नावः इति तु न तत्र द्व्यच इत्यनुवृत्तेः टापासहैकादेशः स्थानेन्तरतमः इति स्वरितः ततो निपातत्वादाद्युदात्तेन ॐ शब्देन ओमाङोश्च इत्युदात्तस्वरितयोरेकादेशस्वरित एवेति हरदत्तादयः असाविति प्रथमान्तस्योपलक्षणं तदाह प्रथमान्तस्येति गार्ग्य इति गर्गादिभ्यो ञञ् अमुष्येति षष्ठ्यन्तस्योपलक्षणं दाक्षेरिति दक्षशब्दादपत्ये अत इङ् अत्रापि ङित्स्वरः प्राप्तः स्यान्तस्येति सेति रूपं विवक्षितं वार्तिकारम्भात् स्य शब्दान्तस्योपोत्तमम् अन्त्यश्चोभयम् उदात्तं भवति देवब्रह्मणो इति। एतावत् पर्यन्तं व्याख्याभागं च वयं गते पाठे पठितवन्तः। अयम् अस्माकं क्रमे तत्र साधारणस्वरप्रकरणस्य षष्ठः पाठः प्रवृत्तः अभूत्। अधुना तावत् साधारणस्वरप्रकरणस्य अस्मत्क्रमे सप्तमः पाठः तत्र आरब्धः भवति। एवं तर्हि तत्र देवब्रह्मणोरनुदात्तः इत्येतस्य अर्थः आदौ पठनीयः। किमुच्यते? अनयोः स्वरितस्य अनुदात्तः स्यात् सुब्रह्मण्यायाम् इति। तत्र उक्तं खलु न सुब्रह्मण्यायां स्वरितस्य उदात्तः इत्यतः सुब्रह्मण्याम् इति अनुवर्तते। सुब्रह्मण्यायाम् इति अनुवर्तते। तर्हि
सुब्रह्मण्य इत्याख्ये निगदे देवशब्दः यः वर्तते ब्रह्मन् इति च यः शब्दः वर्तते तयोः स्वरितस्य स्थाने अनुदात्तः भवति। अनयोः नाम देवब्रह्मणोः इति खलु। अपि च एतौ उभावपि तत्र नाम सुब्रह्मण्य नाम तत्र ब्रह्मण्य एवं सुब्रह्मण्य इत्याख्यनिगदे स्याताम् एतत् शब्दत्वे एतौ द्वौ शब्दौ। तत्र उदाह्रियते देवा ब्राह्मण आगच्छत तर्हि देवाः ब्राह्मण क्षन्तव्यं देवाः ब्रह्माण आगच्छत एवमेव देवाः ब्रह्माण आगच्छत। एतत् शब्दद्वयमपि सुब्रह्मण्य इत्याख्ये निगदे पठितं वर्तते। अतः प्रकृते वा अपि च मा इत्यनयोः यः अच् वर्तते तयोः स्वरितत्वं भवति, परन्तु प्रकृतसूत्रेण देवब्रह्मणोरुदात्तः इत्यनेन अनुदात्तविधानं क्रियते। व्याख्याता किं कथयति इति पश्यामः। कथयति तत्र पूर्वेण स्वरितस्य उदात्ते प्राप्ते अनेन अनुदात्तः विधीयते इत्युच्यते। अनेन उदात्तविधानमेव तत्र क्रियते इति भावः। समीचीनम्। ततः व्याख्याता उदाहरणेपि कथयति। आम् देवा ब्रह्माण इति देवब्रह्मणोर्वैयधिकरण्ये द्वयोः अपि उदात्तत्वम् एवं खलु इत्यस्ति। ततः परस्य अनुदात्तस्य स्वरितः न वा तस्य अनेन अनुदात्तः। तत्र उदात्तात् परतः विद्यमानस्य अनुदात्तस्य स्वरितविधानं पूर्वं पठितं खलु अस्माभिः, तदेव अत्र उच्यमानमस्ति। तस्य अनेन अनुदात्तः आमन्त्रितनिघातस्तूत्तरस्य न पूर्व आमन्त्रित अविद्यमानत्वेन पदात् परत्वाभावात् एवं खलु। पदात् परत्वं नाम न भवति, नाम असिद्धवत्वं भवति इति भावः, अविद्यमानवत्वं भवति इति भावः। यदा तु सामानाधिकरण्यं तदा विभाषितं विशेषवचने इति पूर्वस्य पक्षे विद्यमानत्वात् पदात् परत्वात् ब्रह्माण इत्यस्य निघातोऽपि भवति। अस्मिन् पक्षे देवशब्दे वशब्दस्य एव अनेन अनुदात्तत्वं विधेयं, ब्रह्मग्रहणं तु न कर्तव्यम् इति कथयति। इति व्याख्यागतः विशेषः एतदुदाहरणद्वयमादाय भवति। इदानीम् अग्रिमं सूत्रं वयं पठामः। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति, कथयति स्वरिति। मूलं पश्यामश्चेत् स्वरितात् संहितायाम् अनुदात्तानाम् इत्यस्य सूत्रम्। प्राथमिकम् इदं सूत्रं नाम प्रथमाध्यायस्थं प्रथमे भवम् इदं सूत्रम् अस्ति। तत्र पदच्छेदं कुर्मश्चेत् स्वरितात् इति पञ्चमी विभक्तेः एकवचनान्तं भवति। संहितायां सप्तम्यन्तं पदं भवति। एकश्रुतिः प्रथमान्तं पदं भवति, प्रथमाविभक्तेः एकवचनं। क्षन्तव्यं स्वरितात् संहितायाम् अनुदात्तानां तृतीयं पदं किम् अनुदात्तानाम् इति षष्ठीविभक्तेः बहुवचनान्तं पदं भवति। तत्र आम् एकश्रुतिदूरात् सम्बुद्धौ इत्यतः एकश्रुतिः इति अनुवर्तते। समीचीनम्। तर्हि कः अर्थः सूत्रस्य इति चेत् मूले द्रष्टव्यं। स्वरितात् परेषाम् अनुदात्तानां
संहितायाम् एकश्रुतिः स्यात्। एवं खलु येषाम् अनुदात्तानाम् एकश्रुतिर्भवति इति। अनुदात्तानां जातौ बहुवचनं तेनैकस्य द्वयोर्बहुनां च भवति इति। एकस्य पचति द्वयोः नाम एकस्य उदाहरणमस्ति पचति, द्वयोः अग्निमीळे पुरोहितं, बहुनां तु मूले एव दर्शितं, तन्मूले एव उदाहरणं दर्श्यमानं वर्तते यत्र एकश्रुतिः भवति। सम्यक् अग्निमीळे पुरोहितम् इति एकश्रुतितया वक्तव्यं, तदा स्वरादिकं स्वरः तत्र विशेषतया प्रदर्शनीयः इति न भवति। सम्यक्। ततः अग्रे उदाहरणं पश्यामः। इमं मे गङ्गे यमुने सरस्वती इति। तर्हि पश्यन्तु किमुक्तं सूत्रे, स्वरितात् परेषाम् अनुदात्तानां संहितायाम् एकश्रुतिः स्यात्। तर्हि इमं मे इत्यत्र विद्यमानः यः एकारः वर्तते खलु, सः स्वरितः भवति। ततः परतः विद्यमानानां सर्वेषामपि प्रकृते अनुदात्तत्वं भवति। क्षन्तव्यः, अनुदात्तानां संहितानाम् एकश्रुतिः नाम एतेषाम् अनुदात्तानाम् एकश्रुतिः भवति, एकश्रवणं भवति इति भावः। समीचीनम्। इमं मे इति अस्ति। ततः इमम् इत्यत्र यः इकारः वर्तते सः अनुदात्तः भवति। अस्मत् शब्दस्य स्थाने मे इति आदेशः कृतः भवति खलु, तस्य अनुदात्तं सर्वमपादादौ इत्यनेन अनुदात्तत्वं वर्तते, परन्तु उदात्तादनुदात्तस्य स्वरितः इति सूत्रेण तस्य स्वरितविधानं भवति। एवञ्च गङ्गे यमुने सरस्वती एतेषां त्रयाणामपि आमन्त्रितत्वं वर्तते, अतः आष्टमिकेन आमन्त्रितस्य च इति सूत्रेण अनुदात्तत्वं भवति। परन्तु प्रकृतसूत्रं यद् वर्तते स्वरितात् संहितायाम् अनुदात्तानाम् इत्यनेन सूत्रेण एकश्रुति भवति, एकश्रुति जायते। सम्यक् इति विषयः। अग्रे व्याख्याता अत्र किं कथयन्नस्ति तत् पश्यामः। उदाहरणमादाय विस्तरेण किञ्चन प्रतिपादनं कुर्वन्नस्ति, तदपि पश्यामः। इदं शब्दः प्रातिपदिकस्वरेण अन्तोदात्तः, नाम अस्मिन् उदाहरणे इमं मे गङ्गे यमुने सरस्वती, तत्र इमम् इत्यत्र इदं शब्दः भवति खलु, तद्विषये नाम प्रातिपदिकत्वेन प्रातिपदिकस्वरेण अन्तोदात्तः भवति। प्रातिपदिकस्वरव्यवस्था च प्रातिपदिकस्वरप्रकरणे अग्रे पठिष्यते। विभक्तिरनुदात्तः अनुदात्तौ सुप्पितौ इत्यनेन। सम्यक्। त्यदाद्यत्वे अमिपूर्वः एकादेशः उदात्तः क्व इमम् इत्यत्रैव विचार्यते। मे इत्यनुदात्तम् अनुदात्तं सर्वमपादादौ इत्यधिकारात् तस्य उदात्तादनुदात्तस्य स्वरितः, तस्मात् परेषां गङ्गे प्रभृतीनाम् उदात्तानाम् एकश्रुतिः प्रकृतसूत्रेण इति भावः। सर्वे एते आमन्त्रितनिघातानुदात्ताः इति तु सामान्यतया सर्वोऽपि विशेषः मूले यः उक्तः सः प्रतिपादितः। अधुना अग्रे कथयति, ननु मे इत्यस्य स्वरितस्य उदात्तविधायकं प्रति त्रिपादिस्थत्वात् असिद्धत्वं स्यात्। मे इत्यस्य स्वरितस्य पुनः एषः उद्ग्रन्थस्थः विचारः आरब्धः, सकृत् पठामः। न च स्वरितादित्याश्रयात् सिद्धं क्व वः सुम्ना इत्यादौ चरितार्थत्वात् इति चेन्मयीं तस्यादितुदात्तमर्थह्रस्वम् इत्यारभ्य नवसूत्र्याः स्वस्थानात् उत्कृष्य शास्त्रान्ते भाष्यवार्तिकयोर्निवेशात्। न सुब्रह्मण्यायाम् इति सूत्रे स्वरितस्य तु उदात्तः इति वदता एव काण्डोत्कर्षस्य ज्ञापितत्वाच्च। न च सुब्रह्मण्यम् इति सिद्धः स्वरितोऽस्ति इति वाच्यं, तत्र एकादेश उदात्तेनुदात्तः इति सूत्रवृत्तेरावश्यकत्वात्।
तत्र हि अनुदात्तस्य ग्रहणं नानुवर्तते इति। तत्र असिद्धत्वविषये पूर्वपक्षमुपस्थाप्य तस्य निराकरणम् अथवा समाधानकथनम् उत्तरपक्षत्वेन प्रकृते प्रदत्तं वर्तते इति मूले मूलसम्बद्धः, परन्तु मूले अनुक्तोऽपि कश्चन विषयः विशिष्टः उद्ग्रन्थस्थः अत्र चर्चितः। समीचीनम् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अधुना अग्रिमं सूत्रं तावत् वयं पठामः। तत्र अग्रे सूत्रं भवति उदात्तस्वरितपरस्य सन्नतरः इति। व्याख्याता अपि इङ्गितं करोति उदात्त इत्युक्त्वा। तत्र पदच्छेदम् उदात्तस्वरितपरस्य षष्ठीविभक्तेः एकवचनान्तं भवति। ततः सन्नतरः इति प्रथमान्तं पदं भवति। उदात्तश्च स्वरितश्च उदात्तस्वरितौ तौ परौ यस्मात् सः उदात्तस्वरितपरः तस्य उदात्तस्वरितपरस्य उदात्तः यस्मात् परतः भवति अथवा स्वरितः यस्मात् परतः भवति। उदात्तः यस्मात् परतः भवति सः उदात्तपरः इत्युच्यते। स्वरितः यस्मात् परतः भवति सः स्वरितपरः इत्युच्यते। समीचीनम्। ततः आम् सूत्रार्थः द्रष्टव्यः वर्तते। प्रकृते स्वरितात् संहितायाम् अनुदात्तानाम् इत्यतः अनुदात्तानाम् इत्यनुवर्तते। द्वैतीकमेव इदमपि सूत्रम्। सन्नशब्देन नीचैः अर्थः उच्यते। नाम अनुदात्ततरः, सन्नतरः नाम अनुदात्ततरः इति तत्र सूत्रार्थकरणसमये अपि कथयिष्यते। तेन तु अनुदात्तत्वं लक्ष्यते इत्याह अनुदात्ततर इति मूले सूत्रार्थः द्रष्टव्यः। उदात्तस्वरौ परौ यस्मात् तस्य अनुदात्तस्य अनुदात्ततरः स्यात्। एवं खलु? व्योर्लघुः प्रयत्नतरशाकटायनस्य लघुप्रयत्नतरत्वं तत्र अस्माभिः पठितं खलु पूर्वं। प्रकृते उदात्ततर नैव अनुदात्ततरत्वं नाम अनुदात्तस्य अनुदात्ततरत्वं नाम किञ्चित् इतोपि अतिशयेन अनुदात्तत्वं तत्र भवति इति भावः। एवं खलु? व्याख्याता तदेव कथयति प्रकर्षस्तु अन्यानुदात्तापेक्षः इति। प्रकर्षतत्वं भवति नाम अनुदात्तान्तरं यदत्र विहितं वर्तते खलु तस्य प्रकर्षत्वं भवति नाम अनुदात्तापेक्षया किञ्चित् अधिकम् अनुदात्तं तद् भवति इति भावः। सम्यक्। परन्तु उदात्तस्वरितपरौ यस्मात् तस्य अनुदात्तस्य अनुदात्ततरः इति अपि स्मर्तव्यम्। उदाहरणं द्रष्टव्यं। व्याख्याता इङ्गितं करोति सरस्वती इत्यादि। सरस्वती शुतुद्रि व्यचक्षयत्स्वः इत्यस्ति। तर्हि तत्र आम् सरस्वती शुतुद्रि वस्तुतः इदमेकम् उदाहरणं। व्यचक्षयस्त्वः इत्यतः भिन्नम् उदाहरणमत्र आरब्धं भवति। तदनन्तरं पुनः तत्र पूर्णविरामः स्थापनीयः। अस्तु। सरस्वती शुतुद्रि पदद्वयमपि सम्बोधनान्तं वर्तते, अतः आमन्त्रितसंज्ञा अपि एतेषां वर्तते।
सरस्वती इति यत् पदं वर्तते तस्य आष्टमिकेन आमन्त्रितस्य च इत्यनेन अनुदात्तत्वं भवति। शुतुद्रि इति यद् वर्तते तस्य षाष्ठेन आमन्त्रितस्य च इत्यनेन आद्युदात्तत्वं भवति। अर्थात् प्रथमः अच् प्रकृते उदात्तः वर्तते। एवञ्च उदात्तपरकः अनुदात्तः प्रकृते भवति सरस्वती इति शब्दः सम्बोधने। अतः प्रकृतसूत्रं यद् वर्तते उदात्तस्वरितपरस्य सन्नतरः इत्यनेन सरस्वती इत्यत्र विद्यमानः यः इकारः तस्य अनुदात्ततरत्वं भवति। अनुदात्ततरः अयं स्वरः भवति। तदेव व्याख्याता कथयति अत्र सरस्वती शुतुद्रि मे शब्दमाश्रित्य अत्र मे शब्दमाश्रित्य सरस्वती इत्यस्य आमन्त्रितनिघातः इति कथयति। शुतुद्रिशब्दस्य तु न पादादित्वात् आमन्त्रितस्य चेति षाष्ठेन शुतुद्री इत्यस्य उदात्तं प्रथमम् अक्षरं तस्मिन् परे पूर्वस्य स्वरितीकारस्य सरस्वतीकारस्य सन्नतरः इत्युच्यते। सन्नतर नाम अनुदात्ततरत्वं सन्नतरः नाम अनुदात्ततरः एषः भवति इति भावः। सम्यक्। अग्रे व्यचक्षयत्स्व इति इत्यपि अस्ति खलु उदाहरणमेव। प्रकृते वि इति उपसर्गः भवति तस्य निपाताश्च इति सूत्रेण आद्युदात्तत्वं भवति। ततः परतः अचक्षयत् इति तिङन्तं पदं तस्य तिङदिङः इत्यनेन अनुदात्तत्वं भवति। स्वः इति यः वर्तते पश्चात् नाम तिङन्तात् परतः स्वः इत्यपि अस्ति खलु पदं तस्य फिट् सूत्रेण ण्यङ् स्वरौ स्वरितौ इत्यनेन स्वरितत्वं भवति। अतः स्वरितपरकम् अनुदात्तं प्रकृते लभ्यते। अतः अनुदात्तभूतः यः यकारात् परतः अकारः तस्य प्रकृतसूत्रेण किं सूत्रम् उदात्तस्वरितपरस्य सन्नतरः इत्यनेन सन्नतरः भवति नाम अनुदात्ततरः तरत्वं भवति इति भावः। व्याख्याता कथयति वीति उपसर्गत्वादाद्युदात्तः ततः परस्य आचक्षयति इति तिङन्तस्य तिङदिङ इति निघातः। सम्यक् स्वरिति ण्यङ् स्वरौ स्वरितौ इति स्वरितः तस्मिन् परे यकारः सन्नतरः इति कथयति। इत्यस्ति। इदानीम् अग्रे सूत्रं यत् पठनीयं वर्तते तस्य सूत्रस्य पठनाय नाम अन्तिमं यत् प्रकृते सूत्रं पठनीयं तस्य सूत्रस्य पठनाय आम्रेडितं नाम किम् इति स्मर्तव्यं भवति। अतः प्रकृतग्रन्थकारः तस्य परमाम्रेडितम् इति स्मारयति। तस्य कृतद्वित्वस्य यदा खण्डद्वयं लभ्यते पूर्वखण्डः एकः उत्तरखण्डः अपरः खलु परं यद् भवति नाम परतः यद् विद्यमानं भवति तस्य आम्रेडितसंज्ञा भवति इति भावः इत्यस्ति। तर्हि आम्रेडितं पठितं यत् तत् स्मृतम् अधुना अग्रे अत्र सूत्रं पठ्यते अनुदात्तञ्च अनुदात्तमिति प्रथमान्तं भवति च इति अव्ययपदं भवति। तस्य परमाम्रेडितम् एकक्षणं अनुदात्तञ्च प्रकृते तु एवं तस्य परमाम्रेडितम् इत्यतः आम्रेडितम् इत्येतस्य अनुवृत्तिः भवति। सूत्रार्थः द्रष्टव्यः। द्विरुक्तस्य परं रूपम् अनुदात्तं स्यात्। यस्य द्विः उक्तिः कृता भवति तस्य द्वितीयं नाम अपरं परं वा रूपं यद् भवति तस्य अनुदात्तत्वं भवति। दिवे दिवे इत्यस्ति। द्विरुक्तस्य परं रूपम् अनुदात्तं स्यात्। मानवः आम्रेडितसंज्ञकशब्दः यः भवति द्वितीयरूपभूतः तस्य अनुदात्तत्वं भवति।
दिवे इति चतुर्थीविभक्तेः एकवचनान्तं भवति। वीप्सायां प्रकृते नित्यवीप्सयोः इत्यादिकं कृत्वा द्विवचनं भवति दिवे दिवे। द्वितीयं दिवे इति यः शब्दः वर्तते तस्य प्रकृतसूत्रेण अनुदात्तविधानं भवति। ततः उदात्तानुदात्तस्य स्वरितः इत्यनेन सूत्रेण तत्र दिवे इत्यस्य यः अन्त्यः वर्तते स्वरः अचः तस्य अनुदात्तत्वं भवति इति भावः। अनुदात्तत्वं भवति। दिवे दिवे एवं रीत्या उच्यते। अस्य च अनुदात्तस्य स्वरितविधानं भवति इति उच्यते। केन? उदात्तादनुदात्तस्य स्वरितः, अतः मूले तत्र स्वरितचिह्नं दृश्यते इति भावः। उदात्तात् परतः अनुदात्तः यः भवति सः स्वरितः भवति इति पठितं खलु पूर्वम् इति। अग्रे उच्यते साधारणस्वरा इति व्याख्यात्र। मूले च उच्यते इति साधारणस्वराः कथयति। एकस्मिन्नेव पदे पदद्वयेपि च वर्तमानत्वात् साधारण्यं आद्युदात्तश्च ङनित्यादिर्नित्यम् इत्यादयस्तु एकस्मिन्नेव पदे वर्तमानत्वान् न साधारणाः ते विशिष्टाः वर्तन्ते इति भावः। सम्यक्। अतः साधारणस्वराः अत्र सम्पन्नाः भवन्ति। धातुस्वरान् आदाय वयम् अग्रिमपाठे उपस्थिताः भविष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हृदिवन्तोऽष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम्। एवञ्च धातुस्वरप्रकरणस्यास्य अस्माकं क्रमे एषः अन्तिमः सप्तमः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।